षष्टिरितिये मयूगास्ते श्यामा युगवितव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धाम् शशियुतजटाजूटमकुटाम् वरद्रासत्राणाम् स्फटिकघटिका पुस्तककराम् सगुणन्वानत्वा कदमिव सताम् सन्निदधते मधुक्षीराद्राक्षा मधुरि मधुरीणा फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः करिचिदरुणामेव भवति विरिञ्चि प्रेयस्य करुणकरशृङ्गारलहरी गभीराभिर्वाग्वी विदधति सदां रञ्जनमभि सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वसिन्यादाभिस्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरै तनुच्छायाभिस्ते तरुणधरणि श्रीधरणिभिः दिवं सर्वामूर्भिः अरुणिमणिमग्नां स्मरति यः भवन्तस्यात्रस्य घनहरिणशालीननयना सहोर्वश्यावश्य कति कति न गीर्वाणगणिका मुखं बिन्दुं कृत्वा कुचयुगमद